नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। माया कल्पित मातृता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधी गोचरः मिथ्याबन्ध विधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोचितः। एवं सज्ञातृकत्वमपि किं ज्ञातृजन्यत्वं ज्ञातृव्याप्यत्वं ज्ञातृसमवेतत्वं वा इति विकल्प्य दूषयितुम् आरभ्यते। किमर्थम् इत्युक्ते ज्ञानस्य सज्ञातृकत्वमपि न स्वाभाविकं किन्तु आध्यासिकमेव इति निरूपणाय। तर्हि सज्ञातृकत्वं त्रेधा विकल्प्यते, ज्ञातृजन्यत्वं वा ज्ञातृव्याप्यत्वं वा ज्ञातृसमवेतत्वं वा इति। आद्ये इत्युक्ते ज्ञातृजन्यत्वं सज्ञातृकत्वम् इति पक्षे ईश्वरज्ञाने व्यभिचारः। ईश्वरज्ञाने ज्ञानत्वमस्ति, ज्ञातृजन्यत्वं नास्ति। नैयायिकरीत्या ईश्वरज्ञानस्य अजन्यत्वात्। इदं सर्वं दोषदानं यः पृच्छति तदीयरीत्या इति मन्तव्यं। तस्य रीत्या ईश्वरज्ञानं नित्यं, तत्र ज्ञातृजन्यत्वं नास्ति इति व्यभिचारः। ज्ञाननित्यत्वस्य साधयिष्यमाणत्वाच्च इति। सिद्धान्तरीत्यापि ज्ञानत्वोपलक्षितचैतन्यस्वरूपस्य नित्यत्वं साधयिष्यते। ज्ञानं नित्यम् इति सर्वमपि ज्ञानम् अर्थोपलक्षितप्रकाशस्यैव ज्ञानत्वात् इत्युक्तं खलु। तर्हि चैतन्यात्मना ज्ञानस्य स्वरूपेण नित्यत्वं साधयिष्यते। अतः मुख्यं ज्ञानं यदस्ति चैतन्यरूपं तत् ज्ञातृजन्यं नास्ति। द्वितीयेपि अप्रयोजकता इति। द्वितीयं किं? ज्ञातृव्याप्यत्वं। ज्ञातृव्याप्यत्वं ज्ञाने वक्तव्यं। कोऽर्थः? ज्ञातृव्याप्यत्वं ज्ञाने इत्युक्ते यत्र यत्र ज्ञानं तत्र ज्ञाता इति। तत्र अप्रयोजकता पृच्छ्यते। ज्ञाता मास्तु ज्ञानं यत्र ज्ञानत्वम् अस्तु तत्र ज्ञातृसम्बन्धित्वम् इति किमपि वक्तव्यम्। अथवा यत्र ज्ञानं तत्र ज्ञाता। ज्ञानम् अस्तु ज्ञाता मास्तु। यदि ज्ञानं ज्ञाता न स्यात् तर्हि ज्ञानं न स्यात् इति वक्तव्यम्। तदेव कुतः इति पृष्टे पूर्वमेव दूषितं तत्। तद्विषये यद् वक्तव्यं तदुक्तमेव। अतः अप्रयोजकताशङ्कायां तद्वारकस्तर्कः तव नास्ति। इदम् एकम् अवधेयं। सर्वत्र सज्ञातृकत्वं सज्ञेयत्वम् एतत् सर्वं सम्यगित्येव भाति। एवम् आपाततः दूषणं क्रियते वा इति तथा न चिन्तनीयं। सिद्धान्तिनां गूढाभिप्रायकः ज्ञानम् इत्यस्य इदानीं विवक्षितः अभिप्रायः अर्थोपलक्षितप्रकाशः इति। ज्ञानत्वविशिष्टरूपेण तस्य
एतत् सर्वं स्वाभाविकमेव। ज्ञानत्वविशिष्टरूपेण इत्युक्ते अर्थविशिष्टरूपेण इति न, ज्ञानत्वविशिष्टरूपेण ज्ञेयसम्बन्धित्वं ज्ञातृसम्बन्धित्वम् एतत् सर्वं स्वाभाविकमित्येव। किं तर्हि उच्यमानमस्ति, अर्थोपलक्षितप्रकाशत्वेन ज्ञानत्वम् अत्र वक्तव्यं, तस्य पदार्थस्य सज्ञातृकत्वं स्वाभाविकं न। सज्ञातृकत्वं सज्ञेयत्वम् एतत् सर्वं स्वाभाविकं न इति आशयः। न तृतीयः, तृतीयं किं, ज्ञातृसमवेतत्वं वा इति। ज्ञानं चेत् अवश्यं ज्ञातृसमवेतं भवति। यत्र यत्र ज्ञानत्वं तत्र ज्ञातृसमवेतत्वम् इति व्याप्तिरस्ति। ज्ञानं चेत् अवश्यं ज्ञातरि समवायसम्बन्धेन भवति इति नैयायिकानां प्रसिद्धम्। अतः पृच्छति। न तृतीयः, किं पंक्ति कथमस्ति, ज्ञात्र अजन्यत्ववत् इति अस्ति खलु। ज्ञानजन्यत्ववत् तथा न, ज्ञात्रजन्यत्ववत् ज्ञात्रसमवेतत्वस्यापि सम्भवात् इति पंक्तिः पठनीया। ज्ञात्रजन्यत्ववत् ज्ञात्रसमवेतत्वस्यापि सम्भवात्। यदि अन्यथा वर्तते तर्हि शोधनीयम्। ज्ञात्रजन्यत्वं यथा समर्थ्यते तथा ज्ञात्रसमवेतत्वमपि सम्भाव्यते, समर्थयितुं शक्यते। कुतः इत्युक्ते ज्ञानस्य गुणत्व क्रियात्वयोरनभ्युपगमेन द्रव्याश्रयत्वानुमानायोगात् इति। पूर्वपक्षी किं चिन्तयेत्, ज्ञानं किञ्चित् द्रव्यसमवेतं गुणत्वात् रूपवत् इत्यनुमानं वदेत्। गुणश्चेत् अवश्यं किञ्चित् द्रव्यसमवेतं तद्भवति इति मन्वानं पूर्वपक्षिणं प्रति वदति। त्वदीयप्रक्रियानुसारेण तस्य गुणत्वं भवतु, मदीयप्रक्रियानुसारेण इदानीं गुणत्वं नास्त्येव, गुणत्वं नेष्यते। अतः गुणत्वरूपहेतोः एव अविद्यमानत्वात् गुणत्वेन हेतुना ज्ञातृसमवेतत्वं साधयितुं न शक्यते इत्युक्तं। ज्ञानस्य गुणत्वक्रियात्वयोरनभ्युपगमेन गुणत्वमपि नाङ्गीक्रियते, क्रियात्वमपि नाङ्गीक्रियते इति कृत्वा अवश्यं द्रव्यसमवेतेन भाव्यम् इति नास्ति। द्रव्यसमवेतत्वं मास्तु इति प्रष्टुं शक्यते मया इत्याशयेन इदमुक्तम्। कदाचित् ज्ञातृज्ञेयसम्बन्धेन इव अनुभवस्य विवरणवाक्यस्य च उपपत्तेः। किमुच्यते, यदि भवता एवं यत् सर्वं निराक्रियते तदा सर्वदा अनुभवविरोधो भवति। ज्ञानस्य ज्ञेयसम्बन्धः स्वाभाविकः, ज्ञातृसम्बन्धः स्वाभाविकः, ज्ञातृसमवेतत्वं नास्ति, क्रियात्वं नास्ति, सर्वं निराक्रियते चेत् अनुभवविरोधो भवति इति शङ्कायाः समाधानं मया ज्ञानत्वेन अभिमतस्य पदार्थस्य कदापि ज्ञेयसम्बन्धो नास्ति इति नोक्तम्। कदाचित् ज्ञेयसम्बन्धो भवतु, मम पक्षः कः वर्तते, ज्ञेयसम्बन्धं विनापि सः पदार्थस्तिष्ठति मोक्षदशायाम् इति। संसारदशां पुरस्कृत्य भवान् पृच्छति, अनुभवः इत्युक्ते संसारकालीन अनुभवमादाय खलु भवतः प्रश्नः। संसारकालीन अनुभवः केन वार्यते? ज्ञानं यदा अनुभूयते ज्ञेयसम्बन्धेनैव अनुभूयते इति प्रायेण तदपि कुत्रचित् नास्ति इति प्रदर्शयितुं शक्यं, परन्तु प्रायेण तथैव अनुभूयते। अस्तु, तावता ज्ञातृसम्बन्धं विना ज्ञेयसम्बन्धं विना अपि सः पदार्थः न सिद्ध्यति इति नास्ति इति आशयः। कदाचित् ज्ञेयसम्बन्धत्वेनैव अनुभवस्य विवरणवाक्यस्य च उपपत्तेः। विवरणकारस्य वाक्यमेकम् उद्धृत्य प्रदर्शितमासीत्। किं? ज्ञातुरर्थप्रकाशस्य ज्ञानत्वात् इति विवरणविरोधश्च स्यादिति। ज्ञातुः यः अर्थप्रकाशः तदेव ज्ञानं,
इति विवरणकारेण उक्तमस्ति तद्विरोधो भवति इति पृष्टं। सः विरोधोऽपि नास्ति। यतः ज्ञानं प्रायेण ज्ञातुरर्थप्रकाशरूपं भवति, प्रायेण तथैव भवति इति रीत्या विवरणवाक्यं सङ्गमनीयम्। तेषामपि आशयः अयमेव। मोक्षदशायां तस्य ज्ञातृसम्बन्धो वा विषयसम्बन्धो वा वर्तते इति तु विवरणकारस्तु अवश्यं न वदति। तर्हि कदाचित् कदाचित् ज्ञेयसम्बन्धः, कदाचित् ज्ञातृसम्बन्धः, सर्वम् एतद् अभ्युपगम्यते अस्माभिरपि। अत एव उपलक्षणत्वेन निवेशः कृतः। अर्थोपलक्षितप्रकाशस्य ज्ञानत्वम्। उपलक्षणत्वं कदा सङ्गच्छते? कदाचित् तत्सम्बन्धं विना न भवति खलु। अतः कदाचित् सम्बन्धः इष्यते, कोत्र विरोधः इति आचार्याणाम् आशयः। अनन्तरम् अस्ति ब्रह्म इत्यत्र लकारो न स्यात् इति पृष्टम्। अस्ति ब्रह्म, ब्रह्म अस्ति इत्यस्ति वाक्यं, प्रामाणिकं वाक्यम् इति प्रसिद्धम्। अत्र ब्रह्म इति प्रथमान्तं पदं कथम् इत्युक्ते अस्ति इति क्रियायाः कर्तृकारकं भवति ब्रह्म। तच्च कर्तृकारकम् अस्ति इत्यत्र लकारेण इत्युक्ते ति प्रत्ययेन उक्तम् इति कृत्वा अभिहितकारकं प्रथम। कारकं यदा अन्येन केनचित् शब्देन उच्यते तिङ्कृत्तद्धितसमासैः, प्रायेण अभिधानं च प्रायेण तिङ्कृत्तद्धितसमासैः समासाद्यैः इत्यस्ति। अतः तिङा अभिधानं जातम् इति कृत्वा प्रथमा। एवञ्च ब्रह्मवृत्तिकारकत्वं, कारकम् इति वा ब्रह्मवृत्तिकारकत्वं कर्तृत्वं तिङा अभिहितम् इति कृत्वा प्रथमा इति वक्तव्यम्। इदानीं ब्रह्मणः तर्हि कारकत्वं वक्तव्यं। कारकत्वं कीदृशं कारकत्वं? कर्तृत्वं वक्तव्यं। यदि ब्रह्मणः कर्तृत्वं न स्यात्, अस्ति क्रियां प्रति कर्तृत्वं न स्यात्, तर्हि अस्ति ब्रह्म इति लकारो न स्यात्, अस्ति इति लकारो न स्यात् इत्युक्तं। पूर्वपक्षिणा पृष्टं। तत्र समाधानं दीयते अस्ति ब्रह्मेति च लकारो न ब्रह्मसत्तां प्रति ब्रह्मणः कर्तृत्वमाह। ब्रह्मसत्तां प्रति ब्रह्मणः कर्तृत्वं वक्तुम् अस्ति ब्रह्म इत्यत्र अस्ति इति लकारः आगतः इति न मन्तव्यं। कुतः? नित्यत्वेन तदसम्भवात्। ब्रह्मस्वरूपसत्तायाः नित्यत्वेन तां सत्तां प्रति जनकत्वरूपं कर्तृत्वं ब्रह्मणि न सङ्गच्छते, किन्तु साधुत्वार्थ इति द्रष्टव्यं। साधुत्वार्थं लकारः एवं भवन्ति कुत्रचित् अर्थविशेषं वक्तुम् एव प्रत्ययाः प्रयुज्यन्ते इति नास्ति। तिङन्तं वा इत्युक्ते किञ्चित् पदं सुबन्तमपि न भवति, तिङन्तमपि न भवति चेत् प्रयोगार्हं न भवति। तर्हि प्रयोगार्हता सम्पादनाय एकैकेनापि पदेन सुबन्तेन वा तिङन्तेन वा भाव्यम्। अतः पदसाधुत्वार्थं तिङ् प्रत्ययः आगतः, न कमपि अर्थविशेषं वक्तुम्। एवं भवति, बहुत्र तथा दृश्यते। एकः इति शब्दादुपरि एकवचनप्रत्ययः किमर्थम्? एकः इति एक इति प्रातिपदिकस्यैव एकत्वसङ्ख्या अर्थः खलु। पुनः एकः इति सुप्रत्ययः किमर्थं तत्र? प्रथम एकवचनं किमर्थं? द्वौ इत्यत्र द्विवचनशब्दः किमर्थं? द्वि शब्दस्यैव द्वित्वसङ्ख्यार्थो वर्तते इति स्थिते सत्यं। ततः साधुत्वार्थं प्रत्ययः इति तद्वदेव इदमपि द्रष्टव्यम्। समाप्तम्। इतः परम् अन्यः प्रश्नः क्रियते, ननु प्रमाभ्रमभिन्नं न ज्ञानम् इति। सर्वमपि ज्ञानं प्रमा भ्रम अन्यतरद् भवति। प्रमा वा भवति, भ्रमो वा भवति। ज्ञानम् इत्युक्ते प्रमा भवेत् अथवा भ्रमो भवेत्। प्रमा भ्रम भिन्नं किञ्चित् ज्ञानं नास्ति। इदं किमर्थम् आरभ्यते? आत्मस्वरूपं ज्ञानस्वरूपम् इति भवता उच्यते। आत्मा ज्ञानस्वरूपः। आत्मा ज्ञानस्वरूपश्चेत् आत्मस्वरूपभूतं ज्ञानं प्रमा वा भ्रमो वा इति विकल्पः। न च आत्मस्वरूपं ज्ञानं प्रमा।
कुतः आत्मस्वरूपं ज्ञानं प्रमा आत्मस्वरूपभूतं ज्ञानं प्रमा इति यदि उच्यते तर्हि नैयायिकरीत्या तद्वति तत्प्रकारकत्वम् आत्मस्वरूपे अस्ति इति वक्तव्यं। सः एकः क्लेशः। अथवा तत् मास्तु, नैयायिक अभिमतप्रमात्वं मास्तु, वेदान्त्यभिमतं प्रमात्वं तत्र वक्तव्यम्। अनधिगत अबाधितार्थविषयकत्वम् आत्मस्वरूपभूतस्य ज्ञानस्य अनधिगत अबाधितार्थविषयकत्वरूपं प्रमात्वं तद्वा वक्तव्यम् आत्मस्वरूपे। अस्तु उच्यताम् इति चेत् आत्मस्वरूपेण ज्ञानेन यत् प्रकाश्यते विषयः तस्य अबाधितत्वं वक्तव्यम्। आत्मस्वरूपेण ज्ञानेन यः विषयः विषयीक्रियते तस्य विषयस्य विषये अबाधितत्वं वक्तव्यम्। अस्तु तदपि उच्यताम् इत्युक्ते क्लेशो भवति। तदुच्यते न च आत्मस्वरूपं ज्ञानं प्रमा तद्विषयस्य अविद्यादेस्तात्विकत्वापातात्। अविद्या साक्षिभास्या, शुक्तिरूप्यं साक्षिभास्यम्। एतेषां सर्वेषाम् अबाधितत्वम् आयाति। भविष्यति आत्मस्वरूपं ज्ञानं यदि प्रमा स्यात् साक्षी इत्युक्तं भवति। साक्षिणा यद्यद् भास्यते तत्सर्वम् अबाधितम् इति आपतेत्। अविद्यायाः तात्विकत्वम् इत्युक्तम्। अविद्यायाः अन्ततो गत्वा तत्र प्रमालक्षणे प्रविष्टं यत् अबाधितत्वं तत् संसारकालीन अबाधितत्वमेव इति स्वीकृत्य अस्तु अविद्यायाः अपि संसारकालीन अबाधितत्वम् इष्टापत्तिः इत्युच्यते चेत् तदुपरि प्रष्टव्यं शुक्तिरूप्यस्य अबाधितत्वं स्यात्। तदपि साक्षिभास्यम् इति कृत्वा तद्विषयस्य अविद्यादेस्तात्विकत्वापातात् न च अप्रमा इति। आत्मस्वरूपभूतं ज्ञानं प्रमा इति उच्यते चेत् अयं क्लेशः। अस्तु अप्रमा इत्युच्यताम् अग्रे कोटिः। न च अप्रमा दोषजन्यत्वापातात् इति चेत् या अप्रमा सा दोषजन्या इति व्याप्तिरस्ति। एवञ्च आत्मस्वरूपज्ञानस्य अप्रमात्वे दोषजन्यत्वं स्यात् इति चेत् न। खण्डनं क्रियते। तार्किकसिद्ध ईश्वरज्ञानवत् घटादिनिर्विकल्पकवच्च स्वभावत एव उभयवैलक्षण्येनाप्युपपत्तेः इति। किं खण्डनं कृतं? भवता प्रथमतः या व्याप्ति प्रदर्शिता सा एव सम्यक् न। भवता किं प्रदर्शितं? ज्ञानं चेत् प्रमा वा भ्रमो वा अन्यतरद् भवत्येव इत्युक्तं। तथा नास्ति। ज्ञानं प्रमापि न भ्रमोपि न। एतादृशानि बहूनि ज्ञानानि अस्माभिः न, भवता एव अङ्गीकृतानि वर्तन्ते नैयायिकैः। ईश्वरज्ञानं तार्किकसिद्ध ईश्वरज्ञानवत् तार्किकैः ईश्वरज्ञानं प्रमा इति वक्तुं शक्यते वा? शक्यते खलु? तद्वति तत्प्रकारकत्वमस्ति। तद्वति तत्प्रकारकत्वमस्ति न वा? तर्हि प्रमा इति कुतो न वक्तव्यम् इति चेत् तथा न। या प्रमा सा गुणजन्या इति नैयायिकानां व्याप्तिरस्ति। गुणजन्यत्वम् आपद्येत। प्रमात्वं यदि उच्यते तर्हि गुणजन्यत्वम् आपद्येत इति कृत्वा ईश्वरज्ञानस्य प्रमात्वं नैयायिकैः न वक्तव्यम्। तर्हि ईश्वरज्ञानं भ्रमः इति वक्तुं शक्यते वा? तदपि न शक्यते। यतः दोषजन्यत्वम् आपद्येत। तत् नित्यम् इति स्वीकृतं। तस्मात् गुणजन्यत्वाभावात् प्रमापि न, दोषजन्यत्वाभावात् भ्रमोपि न इति कृत्वा प्रमा भ्रम विलक्षणम् ईश्वरज्ञानम् इति नैयायिकैः स्वीकर्तव्यम् इति एकम् उदाहरणम्। अपरम् उदाहरणं निर्विकल्पकज्ञानं। निर्विकल्पकज्ञानं न प्रमानापि भ्रमस्यान् निर्विकल्पकं। कारिकावली। निर्विकल्पकज्ञानं प्रमाण। कुतः? तद्वति तत्प्रकारकत्वं नास्ति, भ्रमोपि न, तदभाववत्यपि तत्प्रकारकत्वं नास्ति निष्प्रकारकत्वात्। अतः निर्विकल्पकज्ञानं यथा भ्रमप्रमा विलक्षणं तद्वदेव अस्तु। एवञ्च यद्यत् ज्ञानं तत्सर्वं प्रमा भ्रम अन्यतरत्वावच्छिन्नम् इति नास्ति नियमः। उभयवैलक्षण्येनाप्युपपत्तेः तत्रापि उच्यते ईश्वरज्ञानस्य प्रमात्वे गुणजन्यत्वस्य भ्रमत्वे दोषजन्यत्वस्य च आपत्तेः
ईश्वरज्ञानं यदि प्रमा स्यात् तर्हि गुणजन्यत्वं स्यात्, यदि भ्रमः स्यात् तर्हि दोषजन्यत्वं स्यात् उक्तमेव। निष्प्रकारके च निर्विकल्पके तद्वति तत्प्रकारकत्वस्य तदभाववति तत्प्रकारकत्वस्य च अनुपपत्तेः। अतः निर्विकल्पकज्ञानमपि प्रमा भ्रम विलक्षणम्। जन्यसविकल्पकत्वेन भ्रम प्रमा अन्यतरत्व नियमे च अस्माकं क्षत्यभावात् इति। नैयायिकः परिष्करोति, ईश्वरज्ञानं त्यज्यताम्, निर्विकल्पकज्ञानं च त्यज्यताम्। यत् ज्ञानं जन्यं सविकल्पकं तत्सर्वं भ्रमो वा प्रमा वा भवति इति वक्तव्यं। यत् ज्ञानं जन्यम्, अतः ईश्वरज्ञानं व्यावर्त्यते। यत् ज्ञानं सविकल्पकं निर्विकल्पकज्ञानमपि व्यावर्त्यते। एवञ्च ईश्वरज्ञान निर्विकल्पकज्ञान भिन्नं यद्यत् ज्ञानं तत्सर्वं प्रमा वा भवति अथवा भ्रमो वा भवति इति मया उच्यते। इत्युच्यते चेत् उच्यतां, मम क्षतिर्नास्ति। यतः इदम् आत्मस्वरूपभूतम् इति यत् ज्ञानं तत् जन्यमपि न सविकल्पकमपि न। तस्मात् तस्य भ्रमप्रमा विलक्षणत्वेपि दोषो नास्ति। एवञ्च आत्मस्वरूपभूतं ज्ञानं भ्रमप्रमा विलक्षणम् इत्येवं समर्थितम्। जन्यसविकल्पकत्वेन भ्रमप्रमा अन्यतरत्वनियमे अस्माकं क्षत्यभावात् अस्माकं कापि क्षतिर्नास्ति। विलक्षणवृत्तिद्वयोपरागेण च स्वभावतो भ्रमप्रमा विलक्षणस्य अपि आत्मज्ञानस्य तदुभयरूपेण व्यवहारोपपत्तेः इति। किमुच्यते? आत्मज्ञानम् आत्मस्वरूपभूतं यत् ज्ञानं तत् प्रमापि न भ्रमोपि न इति भवता इदानीं समर्थ्यते। तर्हि भ्रमः प्रमा इत्युक्ते किं तत् इति प्रष्टव्यं। कुतः कुतः प्रष्टव्यम् इति चेत् अद्वैतिनां मते सर्वमपि ज्ञानम् आत्मस्वरूपभूतमेव इति अङ्गीकृतमस्ति। सर्वं ज्ञानम् इति पदार्थः सर्वोपि आत्मस्वरूपमेव इत्युक्तम्। एवं चेत् आत्मस्वरूपभूतं ज्ञानम् आत्मस्वरूपं भूतं ज्ञानमादायैव प्रमा भ्रमः इत्यादि व्यवहारस्तु कर्तव्यः। तत् कथं कर्तुं शक्यते इति तस्य उत्तरमुच्यते। स्वरूपमात्रं दृष्ट्वा प्रमा इति वा भ्रमा इति वा वक्तुं न शक्यते, परन्तु वृत्तिर्भवति खलु काचन। तादृशस्वरूप अभिव्यञ्जिका या वृत्तिः तस्याः वृत्तेः विषयः कीदृशः इति परिशीलनीयम्। वृत्तेर्विषयः यदि बाधितः तर्हि तादृशवृत्त्यभिव्यक्तं चैतन्यं भ्रमः इति व्यवह्रियते। स्वरूपेण न, स्वरूपेण तत् चैतन्यं ज्ञानं भ्रमप्रमा विलक्षणमपि बाधितविषयकवृत्त्यभिव्यक्तत्वेन भ्रमत्वव्यवहारस्य विषयो भवति। अबाधितविषयकवृत्त्यभिव्यक्तत्वेन रूपेण प्रमा इति व्यवहारस्यापि विषयो भवति इति व्यवहारद्वयम् एवम् उपपादनीयं, न तु स्वरूपं दृष्ट्वा। तदेव उक्तं विलक्षणवृत्तिद्वयोपरागेण। विलक्षणवृत्तिद्वयं किं तत् विलक्षणवृत्तिद्वयं? बाधितविषयकवृत्तिः अबाधितविषयकवृत्तिः इत्येवं वृत्तिद्वयसम्बन्धम् आलोच्य आत्मा आत्मस्वरूपं ज्ञानं यद्यपि आत्मस्वरूपमेव तत्र अभिव्यज्यते, परन्तु तत् स्वरूपं प्रमा इति वा भ्रमः इति वा व्यवहर्तुं योग्यं भवति। तदुभयरूपेण व्यवहारोपपत्तेः। इतः परम् अन्यः प्रश्नः। न च ज्ञानपदवाच्य भिन्नत्वविवक्षायां पश्यन्तु, अयं विचारः समाप्तः। इदानीं परमप्रकृतं प्रति गन्तव्यम्। अज्ञानत्वं जडत्वम् इति पक्षः प्रचलति। तत्र किं नाम ज्ञानम् इति पृष्टम्। अर्थोपलक्षितप्रकाश एव ज्ञानम् इति उत्तरमुक्तम्। तदुपरि एतावान् कोलाहलः जातः, तत्सर्वं शान्तम्। इदानीम् अस्तु, तर्हि भवदीयो हेतुः कः पर्यवसितः? अर्थोपलक्षितप्रकाशस्यैव ज्ञानत्वात्। तर्हि अर्थोपलक्षितप्रकाशभिन्नत्वं ज्ञानभिन्नत्वम् इति अस्ति। ज्ञानम् इत्यस्य अर्थोपलक्षितप्रकाशः विवक्षितः इति भवता उक्तम्। सः अर्थः ज्ञानपदस्य वाच्यार्थो वा लक्ष्यार्थो वा एतत् सर्वं चिन्तनीयम्। अर्थोपलक्षितप्रकाशः ज्ञानपदस्य वाच्यार्थो न भवति, किन्तु लक्ष्यार्थः।
एतत् सर्वं परीक्ष्य निर्णेतव्यम् इदानीं। तदर्थं प्रश्नः क्रियते, ज्ञानभिन्नत्वम् इति खलु। ज्ञानभिन्नत्वम् इति मूलरूपं, जडत्वं नाम ज्ञानभिन्नत्वं। तत् किं ज्ञानपदवाच्यभिन्नत्वं वा ज्ञानपदलक्ष्यभिन्नत्वं वा इति प्रश्नः क्रियते। ज्ञानपदवाच्यभिन्नत्वम् इत्युक्ते ज्ञानपदस्य यो वाच्यार्थः तद्भिन्नत्वं जडत्वम् इति विवक्षितं वा, अथवा ज्ञानपदस्य यो लक्ष्यार्थः तद्भिन्नत्वं जडत्वम् इति विवक्षितं वा। ज्ञानपदवाच्यभिन्नत्वविवक्षायाम् उपाधेरपि ज्ञानपदवाच्यत्वात् तत्र असिद्धिः इति। ज्ञानपदवाच्यत्वं कुत्र अस्ति? वृत्तिविशिष्टचैतन्ये अस्ति। वृत्तिविशिष्टचैतन्यमेव ज्ञानपदवाच्यम्। अत एव वृत्तौ उत्पद्यमानायां ज्ञानम् उत्पन्नम् इति व्यवहर्तुं शक्यते। वृत्तिगतं धर्मं ज्ञाने आदाय व्यवहारः कर्तव्यः। वृत्तौ विद्यमानं जन्यत्वं ज्ञाने आरोप्य व्यवहर्तव्यं चेत् वृत्तिविशिष्टचैतन्यं ज्ञानपदवाच्यार्थः इति वक्तव्यम्। यदि वृत्तिविशिष्टचैतन्यं ज्ञानपदवाच्यार्थः तर्हि वृत्तेरपि ज्ञानपदवाच्यत्वं वक्तव्यम्। घटत्वविशिष्टघटः घटपदवाच्यार्थश्चेत् घटत्वमपि घटपदवाच्यार्थः खलु। घटत्वावच्छिन्ना व्यक्तिः घटपदवाच्यार्थश्चेत् विशेषणीभूतं घटत्वमपि घटपदवाच्यम्, अन्यथा न भवति। तद्वत् वृत्तिविशिष्टचैतन्यं ज्ञानपदस्य वाच्यम् इति वक्तव्यं। तर्हि तत्र उपाधिभूताया वृत्तिः, चैतन्ये उपाधिभूताया वृत्तिः, उपाधिर्नाम विशेषणमित्यर्थः, विशेषणत्वविवक्षायामेव इत्थं वक्तव्यम्। अतः उपाधिभूताया वृत्तिः तस्याः अपि ज्ञानपदवाच्यत्वं वक्तव्यम्। एवञ्च वृत्तौ, उपाधिभूतायां वृत्तौ ज्ञानपदवाच्यत्वमेव आगतं, न तु ज्ञानपदवाच्यभिन्नत्वम् इति कृत्वा वृत्तेर्मिथ्यात्वं न स्यात्। ज्ञानपदवाच्यभिन्नत्वविवक्षायाम् उपाधेरपि ज्ञानपदवाच्यत्वात् तत्र असिद्धिः। अस्तु, ज्ञानपदलक्ष्यभिन्नत्वम् इति स्वीकुर्मः। ज्ञानपदस्य लक्ष्यार्थः कः इति पृष्टे वृत्तिर्न, किन्तु चैतन्यमात्रम् इति वक्तव्यं। तर्हि चैतन्यमात्रं ज्ञानपदस्य लक्ष्यार्थः, तद्भिन्नत्वम् अन्यत्र सर्वत्र अस्ति इति योजयितुं शक्यते किल इति चेन्न। ज्ञानपदलक्ष्यभिन्नत्वविवक्षायां तु घटादेरपि ज्ञानपदलक्ष्यत्वात् तत्राप्यसिद्धिः इति वाच्यम्। पश्यन्तु, ज्ञानपदेन लक्षणया यदुपस्थाप्यते तद्भिन्नत्वम् इत्युक्ते ज्ञानपदेन लक्षणया अनेके पदार्थाः उपस्थापयितुं शक्यन्ते। ज्ञानपदलक्ष्यत्वं ज्ञानसम्बन्धिषु अनेकेषु विवक्षानुसारेण भवति। कदाचित् अर्थः इति विवक्षाया ज्ञानम् इति केनचित् प्रयुज्येत, बहुधा अस्ति। तथा बहु न दृष्टं, परन्तु ज्ञानम् इत्यर्थे अर्थशब्दप्रयोगः मया बहुधा दृश्यते। अस्मात् वाक्यात् वाक्यार्थः जायते इति केचन वदन्ति। वाक्यार्थबोधः इति विवक्षा। वाक्यार्थबोधो जायते इति वक्तव्ये वाक्यार्थो जायते इति वदन्ति। लक्षणया प्रयोगश्चेत् समीचीनं, भ्रान्त्या प्रयोगः प्रायेण, परन्तु लक्षणया प्रयोगश्चेत् लक्षणया किञ्चित् पदं कुत्र प्रयोक्तव्यम् इति तु विवक्षा एव खलु नियामिका, तात्पर्यं नियामकं। तर्हि ज्ञानपदलक्ष्यभिन्नत्वम् इति यदा उच्यते, ज्ञानपदलक्ष्यत्वं चैतन्ये अस्ति सम्यक्, चैतन्ये एव ज्ञानपदलक्ष्यत्वम् अस्ति वा, अन्यत्रापि ज्ञानपदलक्ष्यत्वं स्यात्, चैतन्यभिन्नेपि ज्ञानपदलक्ष्यत्वं स्यात्। तर्हि चैतन्यभिन्नं यदा किमपि वस्तु ज्ञानपदलक्ष्यं विवक्ष्यते तर्हि ज्ञानपदलक्ष्यत्वमेव तत्र आगतं, न तु तद्भिन्नत्वम् इति। ज्ञानपदलक्ष्यभिन्नत्वस्य तत्र असिद्धिः स्यात् इति वाच्यं। तत्र परिष्कारः क्रियते। इदानीं क्लेशो मास्तु। विशेष्यभिन्नत्वविवक्षायाम् उक्तदोषाभावात् इति। किं ज्ञानपदजन्यप्रतीतिविशेष्यभिन्नत्वम् इति वक्तव्यं। ज्ञानपदजन्या या प्रतीतिः, शक्त्या प्रतीतिः, ज्ञानपदजन्या इत्युक्ते शक्तिप्रयोज्या या प्रतीतिः उपस्थितिः, पदजन्यपदार्थोपस्थितिः ग्राह्या। तत्र विवादो नास्ति खलु। यथा लक्ष्यम् इत्युक्ते लक्ष्यार्थः कः इत्यत्र तत्र तात्पर्यानुसारेण लक्ष्यार्थो भिद्यते,
परन्तु वाच्यार्थस्तु नियतः सर्वदा। अस्तु, ज्ञानपदस्य वाच्यार्थकः वृत्तिविशिष्टचैतन्यम् इति वक्तव्यम्। तर्हि ज्ञानपदजन्य उपस्थितिविषयः शक्त्या ज्ञानपदजन्य उपस्थितिविषयकः, शक्त्या ज्ञानपदजन्य उपस्थितिविषयकः वृत्तिविशिष्टचैतन्यं, विषयाकार वृत्तिविशिष्टचैतन्यं। तत्र विशेष्यं किं? चैतन्यं। तदेव उच्यते। ज्ञानपदजन्य प्रतीति विशेष्यत्वं ज्ञानत्वं, ज्ञानपदजन्य प्रतीति विशेष्यत्वं चैतन्ये एव आगच्छति, न अन्यत्र। अतः तद्भिन्नत्वम् अन्यत्र सर्वत्र लभ्यते इति। प्रतीति शब्देन पदजन्य पदार्थोपस्थितिः ग्राह्या, शक्तिजन्य शक्तिप्रयोज्य पदार्थोपस्थितिः ग्राह्या। एवञ्च ज्ञानपदजन्य प्रतीतिः इत्युक्ते ज्ञानपदजन्य शक्तिप्रयोज्याया पदार्थोपस्थितिः, तादृश पदार्थोपस्थिति निरूपित विशेष्यत्वं ज्ञानत्वं। तद्भिन्नत्वं चैतन्य भिन्ने सर्वत्र आगच्छति, विशेष्यत्वं चैतन्ये आगच्छति इति आशयः। ज्ञानपदजन्य प्रतीति विशेष्य भिन्नत्व विवक्षायाम् उक्तदोषो नास्ति। एवञ्च अज्ञानत्वं जडत्वम् इति पक्षः परिसमापितः। वस्तुतस्तु इदानीं पर्यालोचयन्तु। दृश्यत्वम् इति प्रथमो हेतुः निरूपितः। दृश्यत्वम् इत्यस्य दृग्विषयत्वं, ज्ञानविषयत्वम् इत्यर्थः स्वीकृतः। जडत्वं नाम किं? ज्ञानभिन्नत्वं, तावानेव भेदः। ज्ञानविषयत्वेन एको हेतुः, अत्र ज्ञानभिन्नत्वेन अन्यो हेतुः इत्येव। एवम् आनन्दभिन्नत्वरूपम् अनात्मत्वमपि अनात्मत्वम् उपपाद्यम्। अज्ञानत्वं वा अनात्मत्वं वा इत्यस्ति। अनात्मत्वम् इत्यत्र पृष्टं पूर्वपक्षिणा, आत्मत्वं नाम किं तदुच्यतां प्रथमतः इति। तत्र उच्यते आनन्दरूपत्वमेव आत्मत्वम् इति स्वीकुर्मः। तत्र तेन यः पृष्टः दोषः सः च परिहर्तव्यः। तदुच्यते एवम् आनन्दभिन्नत्वरूपम् आत्मत्वम् उपपाद्यम् वैषयिकानन्दस्यापि ब्रह्मरूपत्वात्। वैषयिकानन्दे आनन्दत्वमेव अस्ति, आनन्दभिन्नत्वं नास्ति इति असिद्धिः न शङ्कनीया। कुतः? वैषयिकानन्दोऽपि आत्मस्वरूपमेव, स्वरूप एव, मात्राम् उपजीवन्ति इति श्रुतेः। अतः वैषयिकानन्दस्यापि ब्रह्मरूपत्वात् तदुपाधिमात्रस्यैव उत्पत्तिविनाशप्रतियोगित्वात्। किमर्थं लिख्यते? वैषयिकानन्दस्य आत्मरूपत्वं न सङ्गच्छते। यदि आत्मस्वरूपं स्यात् तर्हि उत्पत्तिविनाशादिकं न स्यात् इति कश्चित् पृच्छेति। तं प्रति समाधानम् उच्यते तथा न। वैषयिकानन्दस्तु विषयानुषङ्गजनित अन्तःकरणवृत्त्या जायते, विषयानुषङ्गजनित अन्तःकरणवृत्त्या अभिव्यज्यते इति कृत्वा अस्याः अन्तःकरणवृत्तेः जन्यत्वात् आनन्दोऽपि जायते इति भ्रमः। वस्तुगत्या वृत्तिरेव जायते, न तु आनन्दः इत्येवं विरोधपरिहारः सम्भवति। न च ज्ञानभिन्नत्वस्यापि ज्ञानभिन्नत्वस्य आनन्दभिन्नत्वस्य च काल्पनिकस्य ब्रह्मणि सत्वात् तत्र व्यभिचारः इति वाच्यम्। काल्पनिकं ज्ञानभिन्नत्वं, काल्पनिकम् आनन्दभिन्नत्वम्, एतद्वयं ब्रह्मणि भवति। ब्रह्म ज्ञानभिन्नम् इति कस्यचित् भ्रमः, ब्रह्म आनन्दभिन्नम् इति कस्यचित् भ्रमः इत्यादि भ्रमविषयीभूतः यः काल्पनिको भेदः, प्रातिभासिको भेदः, तत् आदाय आक्षेपः क्रियते। तत्तु तादृशभेदवत्वं ब्रह्मण्यप्यस्ति इति मिथ्यात्वाभाववति ब्रह्मणि काल्पनिकज्ञानभिन्नत्वम् अस्ति इति व्यभिचारः। इति न च वाच्यं धर्म्यसमानसत्ताक तद्भेदस्य हेतुत्वात्। धर्म्यसमानसत्ताक तद्भेदः। तर्हि ब्रह्म ज्ञानभिन्नम् इति भेदो न गृहीतुं शक्यते। अत्र धर्मी नाम अनुयोगी इत्यर्थः। भेदस्य अनुयोगी ब्रह्म, तत्समानसत्ताकः भेदः न वक्तुं शक्यते इति कृत्वा एवं निवेशनीयम्। अथवा अनौपाधिकत्वेन वा भेदो विशेषणीयः। भेदः अनौपाधिकभेदो विशेषणीय वक्तव्यः, अनौपाधिकभेदः। अत्र तु यः भेदः भवता काल्पनिकभेदः उच्यते सः औपाधिकः, उपाधिकृतः इति कृत्वा तमादाय प्रष्टुं न शक्यते।
अत्र अनौपाधिकः इत्यस्य अर्थः आहार्यप्रतीति भिन्नप्रतीतिविषयः भेदः अथवा प्रातिभासिकभिन्नभेदः इति वा कर्तुं शक्यते। अनौपाधिकत्वेन वा भेदो विशेषणीयः। तुच्छे पञ्चमप्रकाराविद्यानिवृत्तौ च व्यभिचारपरिहारः पूर्ववत् इति पूर्वमपि इदम् आसीत्। तुच्छे पञ्चमप्रकाराविद्यानिवृत्तौ च व्यभिचारो भवति। ज्ञानभिन्नत्वं तुच्छेऽप्यस्ति, पञ्चमप्रकाराविद्यानिवृत्तौ अप्यस्ति। तर्हि तत्र व्यभिचारः इत्युक्ते अविद्याकालवृत्तित्वम् इति विशेषणं देयम्। अविद्याकालवृत्तित्वं पञ्चमप्रकाराविद्यानिवृत्तौ नास्ति, अविद्याकालवृत्तित्वं नास्ति, तुच्छेपि नास्ति, तस्य वृत्तित्वमेव नास्ति इति कृत्वा तत्रापि व्यभिचारपरिहारः कर्तुं शक्यते पूर्ववत्। एवम् अस्वप्रकाशत्वं वा जडत्वम्, अस्वप्रकाशत्वम् इति कश्चित् विकल्पः दृश्यत्वहेतोः कृते कृतः खलु, सः अस्यापि स्वरूपं भवितुमर्हति। अस्वप्रकाशत्वं दृश्यत्वम् इति तेन पृष्टम्। दृश्यत्वस्य अपि अस्वप्रकाशत्वम् इति परिष्कारः घटते, जडत्वम् इत्यस्यापि अस्वप्रकाशत्वम् इति परिष्कारः घटते इति। तच्च पूर्वमेव उपपादितम् इति शिवम् इति जडत्वहेतुः अनन्तरं परिच्छिन्नत्वमपि हेतुः। किञ्चित् दूरं वक्तुं शक्यते, समयो वर्तते। परिच्छिन्नत्वमपि हेतुः। प्रपञ्चश्च परिच्छिन्नः। परिच्छिन्नो नाम कः इत्युक्ते परिच्छेदत्रयं प्रसिद्धमस्ति, तत्र परिच्छेदद्वयम् अतिप्रसिद्धमस्ति, तृतीयः परिच्छेदः न तथा प्रसिद्धः, बहुभिः नाङ्गीक्रियते, परन्तु अवश्यम् अङ्गीकर्तव्य एव इति वक्तव्यम्। कालतः परिच्छिन्नत्वं, देशतः परिच्छिन्नत्वं, वस्तुतः परिच्छिन्नत्वम् इति। कालतः परिच्छिन्नत्वम् इत्यस्य कोऽर्थः? कस्मिंश्चित् काले एव विद्यमानत्वम् इत्यर्थः। कस्मिंश्चित् काले एव यद् विद्यते तत् कालतः परिच्छिन्नम्, अनित्यम् इत्यर्थः। एवञ्च कालतः परिच्छिन्नत्वं नाम अनित्यत्वं, ध्वंसप्रतियोगित्वम् इत्यर्थः। विनाशी इति यावत्। देशतः परिच्छिन्नत्वं नाम किं? कस्मिंश्चिदेव देशे विद्यमानत्वम्, अविभुत्वम् इत्यर्थः। देशतः परिच्छिन्नत्वम्। तर्हि कोऽर्थः? अत्यन्ताभावप्रतियोगी इत्यर्थः। क्वचित् देशे तस्य अत्यन्ताभावो वर्तते, तर्हि देशतः परिच्छिन्नत्वं नाम अवश्यं तस्य अत्यन्ताभावो भवति, केवलान्वयी न इत्यर्थः। केवलान्वयी न इत्यर्थः, तर्हि अत्यन्ताभावप्रतियोगित्वम् अस्ति। अतः देशतः परिच्छिन्नत्वं नाम अविभुत्वं, केवलान्वयित्वाभावः इति वा। केवलान्वयित्वाभावः इति न पर्याप्तमिति भाति, भवतु पश्यामः। तत्र विभुत्वम् इत्युक्तेपि किञ्चित् न्यूनं भवति। विभुत्वम् इत्युक्ते सर्वमूर्तद्रव्यसम्बन्धित्वम् इत्येव नैयायिकरीत्या परिभाषा। अतः तत्सर्वं न आलोचयतु, परिभाषाः भिन्ना भिन्ना भवन्ति। अतः अत्यन्ताभावः न वक्तुं शक्यते यस्य सः पदार्थः देशतः परिच्छिन्नः। यस्य अत्यन्ताभावः वक्तुं शक्यते सः पदार्थः देशतः परिच्छिन्नः, क्वचित् देशे एव अस्ति इत्यर्थः, सर्वत्र नास्ति इति देशतः परिच्छिन्नत्वं। वस्तुतः परिच्छिन्नत्वं नाम किम् इत्युक्ते सर्वतादात्म्याभावः। सर्वतादात्म्याभावः वस्तुतः परिच्छिन्नत्वं। केनचित् वस्तुना परिच्छिन्नम् इत्यर्थः। वस्तु इत्युक्ते कश्चित् पदार्थः, येन केनापि पदार्थेन यत् परिच्छिन्नं तत् वस्तुतः परिच्छिन्नम् इत्युच्यते, देशं कालं च विहाय। सामान्यम् उदाहरणं नीलो घटः इति। अत्र नैल्यपदार्थः परिच्छेदकः, घटस्य परिच्छेदं करोति। रक्तघटापेक्षया व्यावृत्तिं करोति नैल्यपदार्थः। तर्हि नीलो घटः इत्यत्र नैल्येन
नैल्यपदार्थेन घटे यः परिच्छेदो जायते सः परिच्छेदः वस्तुकृतपरिच्छेदः इति उच्यते। यतोहि नीलरूपं नाम कालो वा देशो वा नास्ति। ब्रह्मानन्दीये अरुणया पिङ्गाक्ष्या इत्यत्र आरुण्यादिना परिच्छिन्नत्वम् इत्युक्तम्। आरुण्यं गुणः। एवञ्च एतदेव वस्तुपरिच्छिन्नत्वं नाम यत् वस्तुना परिच्छिन्नं भवति तत् सर्वात्मकं न इत्यर्थः। यदि सर्वात्मकं स्यात् तर्हि वस्तुना परिच्छेत्तुं न शक्यते। ब्रह्म तु सद्रूपेण सर्वात्मकं। ब्रह्म सद्रूपेण सर्वात्मकं। कोऽर्थः? सदिति सर्वत्र भासते, तदेव तस्य प्रमाणम्। एवञ्च सदित्यंशः सर्वत्र भासते इति कृत्वा सत् न इति कश्चित् पदार्थो दर्शयितुं न शक्यते। शशशृङ्गं न पदार्थः, शशशृङ्गं न पदार्थः। एवञ्च सन्न इति कश्चित् पदार्थो दर्शयितुं न शक्यते इति कृत्वा सदात्मना ब्रह्मणः सर्वात्मकत्वात् तत् वस्तुपरिच्छिन्नं न। अत्यन्ताभावो वक्तुं न शक्यते इति कृत्वा देशपरिच्छिन्नं न। अनित्यत्वं वक्तुं न शक्यते इति कृत्वा कालपरिच्छिन्नमपि न। ब्रह्म देशकालाभ्याम् अपरिच्छिन्नं वस्तुना च अपरिच्छिन्नम् इत्येवं तस्मिन् देशकालवस्तुपरिच्छेदशून्यत्वम् अस्ति। इदमेव त्रिविधपरिच्छेदशून्यत्वं ब्रह्मणि। सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यत्र अनन्तशब्दस्य अर्थः अयं त्रिविधपरिच्छेदराहित्यम् इति। जगति अन्यद् यत्किञ्चित् दृश्यते तत् कदाचित् देशतः परिच्छिन्नं भवति, कदाचित् कालतः परिच्छिन्नं भवति, अथवा वस्तुतः परिच्छिन्नं भवत्येव इति। अनेन अभिप्रायेण परिच्छिन्नत्वमपि मिथ्यात्वे हेतुः इति प्रयुक्तं। तस्य इदानीं खण्डनं कृत्वा समाधानं वक्तव्यम्। परिच्छिन्नत्वमपि हेतुः तच्च देशतः कालतो वस्तुतश्चेति त्रिविधम्। तत्र देशतः परिच्छिन्नत्वम् अत्यन्ताभावप्रतियोगित्वं, कालतः परिच्छिन्नत्वं ध्वंसप्रतियोगित्वं, वस्तुतः परिच्छिन्नत्वम् अन्योन्याभावप्रतियोगित्वं। वस्तुतः परिच्छिन्नत्वम् अन्योन्याभावप्रतियोगित्वम्। अत एव मया उक्तं कस्मिंश्चिदपि पदार्थे सत् न इति अन्योन्याभावो न वक्तुं शक्यते। सन्न इति भेदो न भवति। तस्मात् सद्रूपेण ब्रह्मणः अन्योन्याभावो वक्तुं न शक्यते। घटः सन्न, पटः सन्न इति वक्तुं न शक्यते। तस्मात् सद्भेदः कुत्रापि नास्ति। सद्भेदः कुत्रापि नास्ति इति कृत्वा अन्योन्याभावप्रतियोगित्वं ब्रह्मणि न गच्छति। अतः अन्योन्याभावप्रतियोगित्वं परिच्छिन्नत्वं वस्तुतः परिच्छिन्नत्वम् इति तस्य परिष्कारः उक्तः। इतः परं विचारः। पूर्वपक्षी पृच्छति ननु समवायसम्बन्धेन अत्यन्ताभावप्रतियोगित्वम् इत्युक्ते किं क्रियते? केन सम्बन्धेन अत्यन्ताभावो विवक्ष्यते इति। अत्यन्ताभावः, अन्योन्याभावः, ध्वंसः इति अभावत्रयम् आदाय स्वरूपं निरुक्तमस्ति। एकं स्वीकुर्मः। अत्यन्ताभावप्रतियोगित्वं देशतः परिच्छिन्नत्वं नाम अत्यन्ताभावप्रतियोगित्वम् इत्युक्तं। तदेकं स्वीकृत्य विचारं कुर्मः। अत्यन्ताभावप्रतियोगित्वम् इति हेतुः प्रपञ्चे सर्वत्र अस्ति, ब्रह्मणि नास्ति इति वक्तव्यम्। अहं पृच्छामि केन सम्बन्धेन अत्यन्ताभावप्रतियोगित्वम् इत्युक्ते प्रतियोगितावच्छेदकसम्बन्धः कः विवक्ष्यते? समवायो वा संयोगो वा किमपि वक्तव्यं। नैयायिकः पृच्छति समवायसम्बन्धेन अत्यन्ताभावप्रतियोगित्वम् इति यदा उच्यते तर्हि कोऽर्थः? समवायेन नास्ति इति प्रतीतिसाक्षिकः अत्यन्ताभावः वक्तव्यः। यद्येवम् उच्यते आत्मनि व्यभिचारो भवति, मिथ्यात्वाभाववति आत्मनि समवायसम्बन्धावच्छिन्नप्रतियोगिताः अत्यन्ताभावप्रतियोगित्वमस्ति। कुतः? समवायेन आत्मा नास्ति, समवायेन आत्मा कुत्रापि नास्ति। तस्मात् समवायसम्बन्धावच्छिन्नप्रतियोगिताः अत्यन्ताभावप्रतियोगित्वम् आत्मनि अस्ति। मिथ्यात्वाभाववति आत्मनि व्यभिचारः। कुतः? तस्यापि आकाशादिवत् क्वाप्यसमवेतत्वात् आत्मा कुत्रापि न समवेतः।
समवायसम्बन्धेन कुत्रापि नास्ति। अतः समवायसम्बन्धेन अत्यन्ताभावः आत्मनि अस्ति प्रतियोगित्वम्। अस्तु, संयोगस्य विवक्षा क्रियताम् इत्युक्ते न, संयोगसम्बन्धेन अत्यन्ताभावप्रतियोगित्वम् आकाशादौ असिद्धम् तस्य यावन्मूर्त संयोगित्वनियमात् इति। इयं पङ्क्तिः किञ्चित् अस्वारस्यं जनयेत्। तत् कथं वक्तव्यम् इति। अस्वारस्यं कुतः? प्रागभावप्रतियोगित्वम् इति परिष्कारः कुतो न कृतः इति एकेन प्रश्नः कृतः। इदानीं प्रागभावप्रतियोगित्वम् इति परिष्कारः कुतो न कृतः इति, कुत्र कर्तुं शक्यते इति आलोचनीयं, चिन्तनीयम्। इत्युक्ते ध्वंसप्रतियोगित्वम् इति स्थाने प्रागभावप्रतियोगित्वम् इत्यपि कर्तुं शक्यमासीत् खलु। कालतः परिच्छिन्नत्वम् इत्यस्य ध्वंसप्रतियोगित्वम् इति स्थाने प्रागभावप्रतियोगित्वम् इत्यपि वक्तुं शक्यते। यः पदार्थः उत्पद्यते सोऽपि कालतः परिच्छिन्न एव। परन्तु तर्हि प्रागभावप्रतियोगित्वम् इति किमर्थं नोक्तम् इति प्रश्नः। किं वक्तव्यं समाधानम्? अनादिपदार्थेषु न स्यात्। यतः मिथ्यात्वेन अभिमतेषु पदार्थेषु मध्ये अनादयः केचन वर्तन्ते। विनाशरहितास्तु कोऽपि नास्ति, विनाशरहितास्तु पदार्थाः न भवन्ति। अतः प्रागभावप्रतियोगित्वम् इति परिष्कारे क्रियमाणे सत्यपि कालतः परिच्छिन्नत्वम् इत्यस्य अर्थः लभ्यते, परन्तु अविद्यायां न स्यात्। अविद्यायां प्रागभावप्रतियोगित्वं नास्ति। ध्वंसप्रतियोगित्वम् इत्युक्ते अविद्यायामपि भवति। भूयश्चान्ते विश्वमायानिवृत्तिः इति श्रुत्या अविद्यानिवृत्तेरुक्तत्वात्। अतः प्रागभावप्रतियोगित्वम् इति परिष्कारः न आश्रितः इति समीचीनः प्रश्नः। इदानीं प्रकृतं पश्यामः। इदानीम् एकः दोषः आपादितः अस्ति। संयोगसम्बन्धेन अत्यन्ताभावप्रतियोगित्वम् आकाशादौ असिद्धम् इति। कुतः? आकाशस्य सर्वत्र संयोगः अस्ति। संयोगेन इत्युक्ते आकाशे योजनीयम्। आकाशे अत्यन्ताभावप्रतियोगित्वं वक्तव्यं खलु। आकाशः मिथ्या, तत्र हेतुः अपेक्षते। हेतुः कः? संयोगसम्बन्धेन अत्यन्ताभावप्रतियोगित्वम् इति। संयोगसम्बन्धेन अत्यन्ताभावप्रतियोगित्वम् आकाशे वक्तुं न शक्यते इत्युच्यते। कुतः? आकाशः सर्वमूर्तद्रव्यसंयोगी। सर्वमूर्तद्रव्ये आकाशस्य संयोगः अपेक्षते। तर्हि आकाशे आकाशः संयोगेन नास्ति इति वक्तुं न शक्यते। सर्वेषु मूर्तद्रव्येषु आकाशः संयोगेन अस्ति। अतः आकाशे संयोगसम्बन्धावच्छिन्नप्रतियोगिताक अत्यन्ताभावप्रतियोगित्वं न वक्तुं शक्यते इति पङ्क्त्यर्थो वक्तव्यः आसीत्। परन्तु एवं कथम् उच्यते इति तार्किकाः पृच्छेयुः। यत् आकाशः कुत्रापि नास्ति इति खलु सिद्धान्तः। आकाशः संयोगसम्बन्धेन सर्वत्र वर्तते इति अभिप्रेत्य सर्वमूर्तद्रव्यसंयोगित्वस्य व्याख्यानं न क्रियते। सर्वमूर्तद्रव्यसंयोगित्वं नाम सर्वाणि मूर्तद्रव्याणि आकाशे वर्तन्ते इत्यर्थः। मूर्तद्रव्येषु आकाशः संयोगेन तिष्ठति इत्यर्थो न। कथं तर्हि एवम् आपादनं क्रियते न्यायामृतकारैः इति चेत् न्यायामृतकाराणां तत्र विवक्षाविशेषः। तार्किकरीतिमादाय न पृच्छति सः। न्यायामृतकाराणाम् अथवा मध्वाचार्याणां मतम् आदाय पृच्छति इति मन्तव्यम्। तैः किं कृतमस्ति? आकाशस्य सर्वत्र संयोगः अङ्गीकृतः अस्ति। आकाशः सर्वत्र संयोगेन अस्ति इत्यभिप्रायेण आकाशस्य विभुत्वं तत्पक्षीयाः उपपादयन्ति। तद् आलोच्य प्रश्नः कृतः इत्येव मन्तव्यम्। आकाशः इत्युक्ते शुद्धतार्किकरीत्या इदम् आपादनं न। शुद्धतार्किकरीत्या आकाशे संयोगसम्बन्धावच्छिन्न अत्यन्ताभाव प्रतियोगित्वं वक्तुं शक्यते, अनियोगित्वमेव न वक्तव्यं। सर्वाणि मूर्तद्रव्याणि आकाशे सन्ति। मूर्तद्रव्यसम्बन्धस्तु वर्तते, न वर्तते इति न। मूर्तद्रव्यसंयोगित्वं नाम किं? संयोग अनियोगित्वं। अतः संयोगप्रतियोगित्वं नास्ति। संयोग अनियोगित्वं वर्तते, संयोगप्रतियोगित्वं नास्ति इति कृत्वा वक्तुं शक्यते। भवतां
संयोगप्रतियोगित्वं खलु हेतुः। आकाशे किं नास्ति, अनियोगित्वाभावो नास्ति, अनियोगित्वमेव वर्तते। सर्वमूर्तद्रव्य संयोग अनियोगित्वमेव आकाशे अस्ति, अनियोगित्वाभावो नास्ति। एवञ्च संयोगसम्बन्धावच्छिन्न अत्यन्ताभावीय अनियोगित्वम् इति यदि उक्तं स्यात्, संयोगसम्बन्धावच्छिन्न प्रतियोगिताक एवं संयोगसम्बन्धेन मूर्तद्रव्यम् आकाशे नास्ति इति वक्तुं न शक्यते। संयोगसम्बन्धावच्छिन्न प्रतियोगिताक मूर्तद्रव्यनिष्ठ अभावीय प्रतियोगित्वं, मूर्तद्रव्यं सर्वम् आकाशे संयोगेन अस्ति, अतः मूर्तद्रव्य संयोगित्वम् उक्तम्। तस्मात् मूर्तद्रव्याभावः संयोगसम्बन्धावच्छिन्न प्रतियोगिताकः मूर्तद्रव्य संयोगसम्बन्धावच्छिन्न मूर्तद्रव्यमात्रनिष्ठ सकलमूर्तद्रव्यनिष्ठ अत्यन्ताभावीय अत्यन्ताभावनिरूपितम् अत्यन्ताभावीय अनियोगित्वम्, अत्यन्ताभावस्य अत्यन्ताभावनिष्ठ अत्यन्ताभावीय अनियोगित्वम् एवं वक्तव्यं कथञ्चित्। तदानीं मूर्तद्रव्येषु आकाशे हेतुः वक्तुं शक्यते। अत्यन्ताभाव प्रतियोगित्वकथने कोऽपि क्लेशो नास्ति, संयोगेन आकाशं कुत्रापि नास्ति इति। अतः एतत् मतविशेषम् अभिप्रेत्य इदमुक्तम्। एवञ्च एवम् आपादनम् एतद्वारणाय अमूर्तनिष्ठात्यन्ताभावप्रतियोगित्वम् इत्यभिप्रायेतु इति। अमूर्तनिष्ठ अत्यन्ताभावप्रतियोगित्वं, मूर्तेषु खलु आकाशः संयोगेन अस्ति सर्वत्र, मूर्तपदार्थेषु सर्वत्र आकाशः संयोगेन अस्ति इति कृत्वा मूर्तपदार्थनिष्ठः संयोगसम्बन्धावच्छिन्न प्रतियोगिताकः आकाशात्यन्ताभावो वक्तुं न शक्यते इति कृत्वा तादृश अत्यन्ताभाव प्रतियोगित्वरूपो हेतुः आकाशे नागच्छति। तद्वारणाय अमूर्तनिष्ठत्वं विशेषणं दीयते अत्यन्ताभावे। अमूर्तनिष्ठः यः अत्यन्ताभावः तत्प्रतियोगित्वम् इति परिष्कारे तु आत्मनि व्यभिचारस्तदवस्थः। यतोहि आत्मा अपि अमूर्तेषु पदार्थेषु संयोगसम्बन्धेन नास्ति। आत्मा अमूर्तेषु पदार्थेषु वा मूर्तेषु पदार्थेषु वा संयोगसम्बन्धेन नास्ति इति कृत्वा आत्मन्यपि अयं हेतुरस्ति इति कृत्वा मिथ्यात्वाभाववति आत्मनि अमूर्तनिष्ठात्यन्ताभावप्रतियोगित्वरूपहेतोः सत्त्वाद् व्यभिचारः। अमूर्तनिष्ठः यः अत्यन्ताभावः इत्युक्ते अमूर्तेषु आत्मा नास्ति, संयोगेन आत्मा नास्ति इति प्रतीतिसाक्षिकः आत्मात्यन्ताभावः। तत् प्रतियोगित्वस्य आत्मनि विद्यमानत्वात् व्यभिचारः। आत्मनि व्यभिचारस्तदवस्थः। इदानीं किं क्रियते, एतत् सर्वं त्यक्त्वा केनचित् प्रतियोगितावच्छेदकसम्बन्धविवक्षां विना सर्वसम्बन्धित्वाभावविवक्षायाम् इति एका कोटिः। सर्वसम्बन्धित्वाभावः इति, सर्वसम्बन्धित्वाभावः इत्युक्ते सर्वसम्बन्धावच्छिन्नप्रतियोगिताक अत्यन्ताभावः इति व्याख्यानं न कर्तव्यम्। एवं कश्चन अत्यन्ताभावः अप्रसिद्धो भविष्यति। सर्वे सम्बन्धाः प्रतियोगितायाम् अवच्छेदकाः इति एका स्थितिः नैव भवति। तस्मात् तथा तस्याः पङ्क्तेः अर्थो न वक्तव्यः। यथा एवं भ्रान्त्या व्याख्यानं स्यात्, यतोहि क्रमेण प्रतियोगितावच्छेदकसम्बन्धः कः, किं संयोगो वा समवायो वा इत्येवं विचार्य आगच्छति। इदानीं सर्वसम्बन्धित्वाभावः इत्युक्ते सर्वसम्बन्धावच्छिन्नप्रतियोगिताक अत्यन्ताभावः इति न, एवं व्याख्यानं न कर्तव्यं। किन्तु स्वातन्त्र्येण हेत्वन्तरं सर्वसम्बन्धित्वाभावः इति सर्वसम्बन्धित्वप्रतियोगिक अभाववत्वम् इत्येव। सर्वसम्बन्धित्वस्य अभावः, सर्वसम्बन्धित्वाभावः, सर्वसम्बन्धित्वं नास्ति इति प्रतिसाक्षिकः अभावः। इत्युक्ते केनाभिप्रायेण उच्यते, परिच्छिन्नपदार्थः कदापि सर्वसम्बन्धी न भवति। आत्मा तु सर्वसम्बन्धी, आत्मा सर्वसम्बन्धी खलु, यथा अपरिच्छिन्नत्वात्। एवञ्च परिच्छिन्नत्वम् इत्यस्यैव अयमेव आशयः, सर्वसम्बन्धी इति। अपरिच्छिन्नम् इत्यस्य परिच्छिन्नं वा तर्हि अवश्यं सर्वसम्बन्धी न भवति, यत्किञ्चित् सम्बन्धी एव भवति। अतः परिच्छिन्नत्वं नाम किम् इत्युक्ते सर्वसम्बन्धित्वाभावः इत्येवमस्तु इति चेन्न। सर्वसम्बन्धशून्ये परमात्मनि व्यभिचारः,
परमात्मनि सर्वसम्बन्धित्वाभावो वर्तते। परमात्मा नाम शुद्धात्मा इत्यर्थः। परमात्मा इति भाष्यकारैः बहुत्र शुद्धचैतन्यम् इत्यर्थे परमात्मा परमात्मा इति शब्दप्रयोगः क्रियते, केवलं विशिष्टः ईश्वरः इत्यर्थेन। शुद्धे आत्मनि इत्यर्थः। परमात्मनि इत्युक्ते परमात्मा इत्युक्ते ईश्वरः इत्येव अर्थः वक्तव्यः इति किमपि नास्ति। परमत्वम् उत्कृष्टत्वम्, उत्कृष्टत्वं विवक्षानुसारेण जगन्नियामकत्वेन उत्कृष्टत्वं चेत् ईश्वरः इति भवति। तत्र शुद्धत्वेन अपि उत्कृष्टत्वं भवति खलु। उत्कृष्टत्वं नाम तत्रत्य विशेषः। अतः सर्वसम्बन्धशून्ये शुद्धे आत्मनि व्यभिचारो भवति, सर्वसम्बन्धित्वाभावो वर्तते इति। अज्ञाने सर्वसम्बन्धिन्यसिद्धिश्च इति। अज्ञानं पक्षे प्रविष्टं, तस्य मिथ्यात्वं साधनीयम्। अज्ञानं सर्वसम्बन्धी, यत् सर्वप्रपञ्च उपादानं खलु तत्। यत् सर्वम् इति शब्देन भवता परमात्मा न ग्रहीतुं शक्यते। परमात्मा अपि गृह्यतां, तेनापि सह अज्ञानस्य सम्बन्धो वर्तते। अज्ञानं तदाश्रित्य तिष्ठति। एवञ्च अज्ञानसम्बन्धरहितः कश्चित् पदार्थो नास्ति। अधिष्ठान परम चैतन्ये तु अधिष्ठानत्वेन सम्बन्धः, दृश्यप्रपञ्चे तु कार्यत्वेन सम्बन्धः। एवञ्च दृश्यप्रपञ्चं प्रति जन्यं प्रति कारणत्वात्, अनादि पदार्थान् प्रति प्रयोजकत्वात्, आत्मनि अधिष्ठानत्वात् येन केनचित् रूपेण अज्ञानं सर्वसम्बन्धि। तस्मात् अज्ञाने सर्वसम्बन्धित्वम् अस्ति। अतः सर्वसम्बन्धशून्यत्वं परिच्छिन्नत्वम् इत्युक्ते अज्ञाने असिद्धिः। अज्ञानं पक्षे प्रविष्टं तत्र हेतुर्न स्यात्, भागासिद्धिः इत्येवं अत्यन्ताभावप्रतियोगित्वम् इति पक्षखण्डितः। पक्षः नाम अत्यन्ताभावप्रतियोगित्वं, देशतः परिच्छिन्नत्वं। देशतः परिच्छिन्नत्वम् इत्यस्य यत् परिष्कृतं स्वरूपम् उक्तं तत् खण्डितम्। इतः परं ध्वंसप्रतियोगित्वमपि इति। ध्वंसप्रतियोगित्वम् इति कस्य परिष्कारः? कालतः परिच्छिन्नत्वं। कालतः परिच्छिन्नत्वं नाम ध्वंसप्रतियोगित्वं। तदपि न सङ्गच्छते। कुतः? आकाशादौ असिद्धं तेषां परैः नित्यत्वाभ्युपगमात्। हेतुः परमतसिद्धः अपेक्षते खलु। परेणापि सम्मत एव हेतुः प्रयोक्तव्यः। तर्हि आकाशादिकं पक्षे निक्षिप्य आकाशे परेण असम्मतं हेतुं कथम् उपन्यस्यति भवान्? साध्यं तु परमतसिद्धं न भवेत्। साध्यं परमतसिद्धं चेत् सिद्धसाधनं भविष्यति, परन्तु हेतुः परमतसिद्धः अपेक्षते, दृष्टान्तोऽपि परमतसिद्धः अपेक्षते। परस्तु नैयायिकश्चेत् तस्य आकाशे नित्यत्वम् अङ्गीकृतमस्ति तेन। तस्मात् ध्वंसप्रतियोगित्वरूपं कालतः परिच्छिन्नत्वम् आकाशे नास्ति। अतः आकाशांशे स्वरूपासिद्धिः, भागासिद्धिः भवति परैर्नित्यत्वाभ्युपगमात्। एवं अन्योन्याभावप्रतियोगित्वं च आत्मनि व्यभिचारी। अन्योन्याभावप्रतियोगित्वम् इति कस्य परिष्कारः? वस्तुतः परिच्छिन्नत्वम् इत्यस्य परिष्कारः। तत् अन्योन्याभावप्रतियोगित्वम् इत्युच्यमाने आत्मन्यस्ति घटः आत्मा न इति अन्योन्याभावप्रतियोगित्वं नास्ति वा? घटः आत्मा न इति अन्योन्याभावः। अस्य अन्योन्याभावस्य कः प्रतियोगी? आत्मा एव। तर्हि अन्योन्याभावप्रतियोगित्वरूपो हेतुः आत्मनि मिथ्यात्वाभाववति आत्मनि अस्ति। अतः व्यभिचारः। तस्य जडनिष्ठ अन्योन्याभावप्रतियोगित्वात्, आत्मनः जडनिष्ठ अन्योन्याभावप्रतियोगित्वात्। जडनिष्ठः यः अन्योन्याभावः, जड अनुयोगिक अन्योन्याभावः इत्यर्थः। घटः आत्मा न इति अन्योन्याभावः। तादृश अन्योन्याभावप्रतियोगित्वमस्ति। अन्यथा, अन्यथा इत्युक्ते तत् नास्ति इति उच्यते। तर्हि जडत्वं जडत्वापत्तेः। जडः आत्मा न इति न वक्तव्यं वा? यदि न वक्तव्यं तर्हि आत्मा जड एव स्यात्। आत्मा जडो वा? न। तर्हि जडः आत्मा न, आत्मा जडो न, एतत् सर्वं वक्तव्यं खलु। त्वयापि वक्तव्यं, मयापि वक्तव्यम्। अन्यथा आत्मनः जडत्वं स्यात्। जडनिष्ठ अन्योन्याभावप्रतियोगित्वं यदि आत्मनि नास्ति तर्हि आत्मनः जडत्वमेव स्यात्। तस्मात् अवश्यं त्वयापि जडनिष्ठ अन्योन्याभावप्रतियोगित्वम् आत्मनि अङ्गीकर्तव्यम्। अतः अयमपि हेतुः कर्तुं न शक्यते इति चेत् न। इतः परं खण्डनम् अद्य उपसंहरामः। श्रीगुरुभ्यो नमः।
ओम तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते